वकर्षणं जिष्णोऽस्य वाजिनः सुरभिनः मुखाकरतडगुं तारिखतो दधिष्णान्यं समर्पयामि दधिष्णानादियो प्रान्ते पुनः शुद्धजलसे थोड़ा सा जल छोड़े शुद्धबालः सर्वशुद्धबालो मृदुलस्ताः अश्विना श्वेतः श्वेताक्षीरूणस्ते पशुपतये कर्णाज्यामावृत्तान्नभोरूपा पर्जन्याः शुद्धोदकजलस्नानादियो प्रान्तिः स्वाहा नवनीतं समुत्पन्नं सर्वसन्तोषकारकं मतमं महाग्रहितोऽसिन्द्राय त्वां जुष्टमं महाक्षुसारसमुद्रभूता सर्गराः पुष्टिदा शुभं मामलापहारिका दिव्या स्नानार्थ्यं तीर्थतां महानर्दीश्वर सतो देखवे नमः बाहुभ्यामतते नमः जाते रुद्रशिवातनूरघोरापापकाशिनीः तयः नस्तनुवासन्तमया गिरिशन्ताभिः चाकशीः जामिखुं गिरिशन्तहस्ते विवर्तस्तवे शिवां गिरितां कुरु माहिगुंसि गुरुः जगताः शिवेन वचसा तां गिरिसाक्षा वदामसि यथा नः सर्वमि जगदयक्षगुंसमना।